గురుభ్యో నమ ఇది అర్జునకృత దుర్గా స్తోత్రము ఇది ముఖ్యముగా భయానికి విముక్తి కొరకు శక్తి మరియు ధైర్యము సంకట నివారణ విజయము మరియు పురోగతి కొరకు సంఘర్షణలో విజయం కొరకు ఆధ్యాత్మిక స్థా శాంతి మరియు స్థిరత్వం కొరకు ఉపయోగపడను అర్జున ఉవాచ నమస్త సిద్ధసేనాని ఆయేమందరవాసిని కరికాళీ కాపారీ కపిష్ణపి భద్రకాళీ నమోస్తుభ్యం మహాకాళీ నమోస్ చండీ చండే నమస్తుభ్యం తారిణీవరవర్ణిని కాట్యాయనీ మహాభాగే कराळी विजये जये शिकिविञ्चध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गकीटकधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषास्पृक्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमे शाकम्भरीश्वेते कृष्णे कैटवनाशिनी हिरण्याक्षी विरूपाक्षी नमोस्तुते नमोऽस्तुते वेदश्रुतिमहापुण्ये ब्रह्मज्ञेजेतवेदसी जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्याविद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारा स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तदा वेदान्त उच्यते स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं तत्प्रसादाद्रणाजिरे कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताळे युद्धे जयसि दानवान् त्वं जम्भनि मोहिनी च माया ह्रीश्रीस्तदैव च सञ्झाप्रभावती चैव सावित्रीजननी तदा तुष्टिपुष्टिधृतदीप्ति चन्द्रादित्याभिवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः इति श्रीमान् महाभारते भीष्मपर्वेण त्रयोविंशोऽध्याये अर्जुनकृता दुर्गास्तोत्रम् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि తన్నో లక్ష్మీ ప్రచోదయా